कृष्ण मुरारी की। आरती कुंज बिहारी की, श्री गिरधर कृष्ण मुरारी की। आरती कुंज बिहारी की, श्री गिरधर कृष्ण मुरारी की। आरती कुंज बिहारी की, श्री गिरधर कृष्ण मुरारी की। गले में बैजंती माला, बजावे मुरली मधुर बाला। श्रवण में कुंडल झलकाला, नंद के आनंद नंद लाला। गगन सम अंग कांति काली, राधिका चमक रही काली। लतन में Thank you, Uma ji. Thank you ji. Kavitha ji, சொல்றீங்களா? ஆ, சொல்றேன் ஜி. ஜெய் ஸ்ரீ கிருஷ்ணா ஜி. ஜெய் ஸ்ரீ கிருஷ்ணா. तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं ते येन मामुपयान्ति ते। अहमात्मा गुडाकेश सर्वभूताशयस्थितः, अहमादिश्च मध्यं च भूतानामन्त एव च। जय श्री कृष्ण जी. Jai Sri Krishna. Thank you ji. Thank you. Screen தெரியறதா? வீல். ஆ, தெரியறது. So நான் ஸ்பின் பண்றேன் இப்போ. எல்லார் பேரும் போட்டிருக்கேன். ஒரு தடவை கன்ஃபார்ம் பண்ணிடுறீங்களா, உங்க பேர் இருக்கான்னு? நேத்திக்கு சொல்லாதவங்க. ஜெய். இருக்குமா. ஸ்ரீ ஜி, சுபஸ்ரீ ஜி, இருக்கு, கவிதா ஆ. ஜி, லக்ஷ்மி கோபால் ஜி, மைதிலி G, Rama G, Jaya G, Subhashini G, Shyamala G and Kameswari G. என்னுடைய ராஜேஷ். நேம் இல்லையேம்மா. அம்மா, யாருது? என்னுடைய நேம் இல்ல. கிரிஜா கைலாசன். ஆ, ஓகே. காமேஸ்வரி ஜி சொல்லிட்டார் போல இருக்குல்ல? இல்லையே, காமேஸ்வரி ஜி சொல்லியே. சொல்லல இன்னும். இருக்கீங்கம்மா? ராஜி ஜி, ராஜி ஜி, இது நாளைக்கு இன்க்ளூட் பண்ணலாம். அவங்க இன்னைக்கு இல்ல, சோ நான் ஆட் பண்றேன். அம்மா, அம்மா, எனக்கு ஃப்ரைடே தானே போட்டிருக்கீங்க? இன்னைக்கு ஏதாவது சொல்லணுமா? இப்போ இன்னைக்கு ரொட்டேட் பண்ணி உங்க பேர் வந்ததுன்னா இன்னைக்கு சொல்லணும். சாப்டர் 13, சஸ்வர். 13 என்ன ஸ்லோகம்மா? சஸ்வர், ஃபுல் சாப்டர். அப்படியா? ஓ. சொல்றீங்களா? ஆ, சொல்றேனே. இல்ல, உங்க பேர் வந்ததுன்னா. இப்போ நான் ரொட்டேட் பண்ணுவேன் வீல. உங்க சான்ஸ் வந்ததுன்னா நீங்க இன்னைக்கு சொல்லுங்க. சரி, ஓகேம்மா, ஓகேம்மா. சரியா? ஜெயஸ்ரீ ஜி, சொல்ல முடியுமா? ஆ, எனக்கு முடியும், முடியுமா? ஒரு நிமிஷம். கேக்குறதா? ஆ, கேக்குது. ஒரு நீங்க நிமிஷம். பிடிஎஃப் வச்சிருக்கீங்களா, எப்படி? இல்ல, நீங்க ஸ்கிரீன் தான் ஷேர் பண்ணணும். ஓகே, ஷூர். தேங்க்யூம்மா. ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता, अथ त्रयोदशोऽध्यायः। श्रीभगवानुवाच, इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते, एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रं क्षेत्रज्ञै चापि मा विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयो ज्ञायै यत्तज्ज्ञानं मतं मम। तत्क्षेत्रं यच्च यादृक् च यद्विकारि यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतैः छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। महाभूतान्यहङ्कारो बुद्धिर्व्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः। इच्छा द्वेषः दुःखं सङ्घातश्चेद चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। अमानित्वमदम्भित्वमहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः। इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम्। असक्तिरनभिष्वङ्गः पुत्रदार गृहादिषु नित्यं च समचित्तत्वमिष्टानिष्टोपपत्तिषु। मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वमरतिर्जनसंसदि। अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तमज्ञानै यततोऽन्यथा। ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते। सर्वतः पाणिपादं तत् सर्वतोक्षि शिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च। बहिरन्तश्च भूतानामचरैञ्चरमेव च सूक्ष्मत्वात् तत विज्ञेयं धूरस्थैञ्चान्तिके च तत्। अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च। ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते ज्ञानज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम्। इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते। प्रकृतिं पुरुषं चैव विध्यनादि उभावपि विकारां च गुणां चैव विद्धि प्रकृतिसम्भवान्। कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते, पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्, कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु। उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः, परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः। य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते। ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना, अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे। अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते, तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं, क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं, विनश्यत्स्व विनश्यन्तै यः पश्यति स पश्यति। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं, न हीनस्त्यात्मनात्मानं ततो याति परां गतिम्। प्रकृत्यैव च कर्माणि क्रियकर्माणि सर्वशः, यः पश्यति तथात्मानमकर्तारं स पश्यति। यदा भूतपृथग्भावमेकस्थमनुपश्यति, तत एव च विस्तारं ब्रह्म सम्पद्यते तदा। अनादित्वा निर्गुणत्वात् परमात्मायमव्ययः, शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। यथा सर्वगतं सौक्ष्म्यादाकाशं नोपलिप्यते, सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते। यथा प्रकाशयत्येकः कृत्स्नलोकमिमं रविः, क्षेत्रक्षेत्री तथा कृत्स्नं प्रकाशयति भारत। क्षेत्रक्षेत्रज्ञयोरेवमन्तरं ज्ञानचक्षुषा, भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। Thank you G. நீங்க பிடிஎஃப் வச்சு படிச்சிருந்தா நீங்க 7 மினிட்ஸ்ல முடிச்சிருப்பேன். இது வர லேட் ஆயிட்டு உங்களுக்கு ஸ்கிரீன். ஆமா ஆமா கரெக்ட். நான் ஆபீஸ்ல இருக்கனால பண்ண முடியல. ஸ்கிரீன் தெரியுறதா வீல்? இல்ல, இன்னும் வரல. இப்ப தெரியறது. தெரியறதா? ஓகே. ம். ஸ்பின் பண்றேன். Shreeji. Jai Sri Krishna. நான் பிடிஎஃப் வச்சு படிச்சுக்கிறேன். ஓம் ஸ்ரீ பரமாத்மனே நமः. श्रीमद्भगवद्गीता, अथ त्रयोदशोऽध्यायः. श्रीभगवानुवाच. इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते. एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः. क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत. क्षेत्रक्षेत्रज्ञयोर्ज्ञानै यत्तज्ज्ञानं मतं मम. तत्क्षेत्रं यच्च यादृक् च यद्विकारि यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु. ऋषिभिर्बहुधा गीतैः छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः. महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः. इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः. एतत् क्षेत्रं समासेन सविकारमुदाहृतम्. अमानित्वमदम्भित्वमहिंसा क्षान्तिरार्जवम्. आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः. इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च. जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम्. असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु. नित्यं च समचित्तत्वमिष्टानिष्टोपपत्तिषु. मयि चानन्ययोगेन भक्तिरव्यभिचारिणी. विविक्तदेशसेवित्वमरतिर्जनसंसदि. अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम्. एतज्ज्ञानमिति प्रोक्तमज्ञानै यदतोऽन्यथा. ज्ञेयं यत् तत् प्रवक्ष्यामि यज्ज्ञात्वामृतमश्नुते. अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते. सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम्. सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति. सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम्. असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च. बहिरन्तश्च भूतानामचरं चरमेव च. सूक्ष्मत्वात्तदविज्ञेयं दूरस्थं चान्तिके च तत्. अविभक्तं च भूतेषु विभक्तमिव च स्थितम्. भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च. ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते। ज्ञानैर्ज्ञेयैः ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानैः ज्ञेयैः चोक्तं समासतः। मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते। प्रकृतिं पुरुषं चैव विध्यनाधिउभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान्। कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते। पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः। परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः। य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते। ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे। अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते। तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः। यावत् संजायते किञ्चित् सत्त्वं स्थावरजङ्गमम्। क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं। विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं। न हीनस्त्यात्मनात्मानं ततो याति परां गतिम्। प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः। यः पश्यति तथात्मानमकर्तारं स पश्यति। यदा भूतपृथग्भावमेकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा। अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः। शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। यथा सर्वगतं सौक्ष्म्यादाकाशं नोपलिप्यते। सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते। यथा प्रकाशयत्येकः कृत्स्नल्लोकमिमं रविः। क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत। क्षेत्रक्षेत्रज्ञयोरेवमन्तरं ज्ञानचक्षुषा। भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्र क्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। Super ji, thank you much. 1 minute. Thank you. 1 minute ಆಯ್ತಾ? ನಮ್ ஓகே, ஸ்கிரீன் தெரியறதா? தெரியல. வீல் தெரியறதா? இப்ப தெரியுது. தெரியுது. So wow. Kameshwari ji. சொல்லட்டுமா? Screen. Jai Sri Krishna. நானும் பிடிஎஃப் படிச்சுக்கிறேன்ப்பா. ஆ, ஓகே. ஓம் ஸ்ரீ பரமாத்மனே நமः. श्रीमद्भगवद्गीता अथ त्रयोदशोऽध्यायः. श्रीभगवानुवाच. इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते. एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः. क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत. क्षेत्रक्षेत्रज्ञयो ज्ञानै यत्तज्ज्ञानं मतं मम. तत्क्षेत्रे यच्च यादृक् च यद्विकारि यदश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु. ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः. महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च. इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः. इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः. एतत् क्षेत्रं समासेन सविकारमुदाहृतम्. अमानित्वमदम्भित्वम् अहिंसा शान्तिरार्जवम्. आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः. इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च. जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम्. असक्तिरनभिष्वङ्कः पुत्रदारगृहादिषु. नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु. मयि चानन्ययोगेन भक्तिरव्यभिचारिणी. विविक्तदेशसेवित्वम् अरतिर्जनसंसदि संसदि. अत्यात्मज्ञाननित्यत्वं तद्वज्ञानार्थदर्शनम्. एतज्ज्ञानमिति प्रोक्तम् अज्ञानैयतदोऽन्यथा. ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्मामृतमश्नुते. अनादिमत्परं ब्रह्म न सन्तन्नासदुच्यते. सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम्. सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति. सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम्. असक्तं सर्वपृच्छैव निर्गुणं गुणभोक्तृ च. बहिरन्तश्च भूतानाम् असरञ्चरमेव च. सूक्ष्मत्वात् तद्विज्ञेयं दूरस्थं चान्तिके च तत्. अविभक्तं च भूतेषु विभक्तमिव च स्थितम्. भूतभर्तृ तज्ज्ञेयं कृषिष्णु प्रभविष्णु च. ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते. ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम्. इति क्षेत्रं तदा ज्ञानं ज्ञेयं चोक्तं समासतः. मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते. प्रकृतिं पुरुषं चैव विद्यनादि उभावपि. विकारां च गुणांश्चैव विद्धि प्रकृतिसम्भवान्. कार्यकरणकर्तृत्वे हेतु प्रकृतिरुच्यते. पुरुषसुखदुःखानां भोक्तृत्वे हेतुरुच्यते. पुरुषप्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्. कारणं गुणसङ्गोऽस्य सदसत्योनिजन्मसु. उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः. परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः. य एव वेत्ति पुरुषं प्रकृतिं च गुणैः सह. सर्वथा वर्तमानोऽपि न स भूयोऽपि जायते. ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये तेवमजानन्तः श्रुत्वान्येप उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरदर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरम् विनश्यस्व विनश्यन्त यः पश्यति स पश्यति। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरम् न हिनस्त्यात्मनात्मानं ततो याति परां गतिम्। प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति। यदा भूतभृदक्भावं एकस्तमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा। अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। यथा सर्वगतं संस्यात् आकाशन्नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते। यथा प्रकाशयत्येकः कृत्स्नलोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत। क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। जय श्रीकृष्ण। Jai Shri Krishna. 5 மினிட்ஸ்ல முடிச்சாச்சு, 5 மினிட்ஸ். கொஞ்சம் ஃபாஸ்ட். ரொம்பவே ஃபாஸ்ட். இன்னொன்னு ஒண்ணு இன்னைக்கு பண்ணலாமா? இன்னொருத்தர் சொல்லலாம்ப்பா. ஆ. கிரிஜா ஜி. நம்ம பேரே வராது. கிரிஜா ஜி சொல்றீங்களா? கிரிஜா ஜி இருக்காங்களா? இல்ல கிளாஸ்ல. சோ இன்னொரு ரவுண்ட் அடிச்சிடுங்க. அது தெரியறது இல்ல ஸ்கிரீன். தெரியுது. அது ஆனா அந்த வீல் ரொட்டேட் ஆறது தெரிய மாட்டேங்கிறது. மைத்திலி ஜி இருக்கீங்களா கிளாஸ்ல? ரொட்டேட் ஆறதே தெரியல இல்ல ஆனா. மைதிலி வந்து கிளாஸ்லயே இல்ல மாதிரி இருக்கு. சுபாஷினி ஜி சொல்றீங்களா? சொல்றேம்மா. ஜெய் ஸ்ரீ கிருஷ்ணா. ஜெய் ஸ்ரீ கிருஷ்ணா. சொல்லுங்க. ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ त्रयोदशोऽध्यायः। श्रीभगवानुवाच। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयो ज्ञानै यत्त ज्ञानं मतं मम। तत्क्षेत्रं यच्च यादृक्ष यद्विकारि यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रैः पदैश्चैव हेतुमद्भिर्विनश्चितैः। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। अमानित्वमदम्भित्वमहिंसा शान्तिरार्जवम्। आचार्यो भाषणं शौचं स्थैर्यमात्मविनिग्रहः। इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च। जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम्। असक्तिरनभिष्वङ्क पुत्रधारगृहातिषु। नित्यं च समसिद्धत्वमिष्टानिष्टोपपत्तिषु। मयि चान्यन्ययोगेन भक्तिरव्यभिचारिणी। विविक्तदेशसेवित्वमरतिर्जनसंशति। अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम्। एतत् ज्ञानमिति प्रोक्तमज्ञानै यथतोऽन्यथा। यज्ञेयै यत्यत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते। अनादिमत्परं ब्रह्म न सत्तन्नासु तुच्यते। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं। सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम्। असक्तं सर्वभूतैव निर्गुणं गुणभोक्तृ च। बहिरन्तश्च भूतानामचरं चरमेव च। सूक्ष्मत्वादतदत् विज्ञेयं दूरस्थं चान्तिके च तत्। अविभक्तं च भूतेषु विभक्तमिव च स्थितं। भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च। ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते। ज्ञानैर्ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम्। इति क्षेत्रं तदा ज्ञानै ज्ञेयै चोक्तं समासतः। मद्भक्त एतत् विज्ञाय मद्भावायोपपद्यते। प्रकृतिं पुरुषं चैव विद्यनाधीवुभावपि। विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान्। कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते। पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। पुरुषः प्रकृतितो हि भुङ्क्ते प्रकृतिजान् गुणान्। गुणैः सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते। ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि परदर्शभ। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यन्तै यः पश्यति स पश्यति। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नश्यात्मनात्मानं ततो याति परां गतिं। प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानमहत्तारं स पश्यति। यथा भूतपृथग्भावम् एकस्तम्यमनुपश्यति तदैव च विस्तारं ब्रह्म सम्पद्यते तथा। अनादित्वान् निर्गुणत्वात् परमात्माव्यमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। यथा सर्वकथं सौक्ष्म्याताहासान् नोपलिप्यते। सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते। यथा प्रकाशयत्येकः कृष्णलोकमिमं रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत। क्षेत्रक्षेत्रज्ञयोरेव मन्दारै ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम्। ॐ तत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञ विभागयोगो नाम त्रयोदशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। जय श्रीकृष्ण। Jai Shri Krishna. Thank you, Subhashini ji. Thank you very much. So, ಇದು ಜೈ ಶ್ರೀ.